अथ 15 सर्गः। मेधावी तु ततो ध्यात्वा स किञ्चिदिदमुत्तरम् लब्धसंज्ञस्ततस्तम् तु वेदज्ञो नृपमब्रवीत्। इष्टिम् तेऽहम् करिष्यामि पुत्रीयाम् पुत्रकारणात् अथर्वशिरसि प्रोक्तैर्मन्त्रैः सिद्धाम् विधानतः। ततः प्राक्रमदिष्टिम् ताम् पुत्रीयाम् पुत्रकारणात् जुहावाग्नौ च तेजस्वी मन्त्रदृष्टेन कर्मणा। ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः भागप्रतिग्रहार्थम् वै समवेता यथाविधि। ताः समेत्य यथा न्यायम् तस्मिन् सदसि देवताः अब्रुवन् लोककर्तारम् ब्रह्माणम् वचनम् ततः। भगवंस्त्वत्प्रसादेन रावणो नाम राक्षसः सर्वान्नो बाधते वीर्याच्छासितुम् तन्न शक्नुमः। त्वया तस्मै वरो दत्तः प्रीतेन भगवंस्तदा मानयन्तश्च तम् नित्यम् सर्वम् तस्य क्षमामहे। उद्वेजयति लोकान् स्त्रीनुच्छ्रितान् द्वेष्टि दुर्मतिः शक्रम् 13 राजानम् प्रदर्शयितुमिच्छति। ऋषीन् यक्षान् स गन्धर्वान् ब्राह्मणानसुरांस्तथा अतिक्रामति दुर्धर्षो वरदानेन मोहितः। नैनम् सूर्यः प्रतपति पार्श्वे वाति न मारुतः चलोर्मिमालीतम् दृष्ट्वा समुद्रोऽपि न कम्पते। तन्महन्नो भयम् तस्माद्राक्षसाद्घोरदर्शनात् वधार्थम् तस्य भगवन्नुपायम् कर्तुमर्हसि। एवमुक्तः सुरैः सर्वैश्चिन्तयित्वा ततोऽब्रवीत् हन्तायम् विदितस्तस्य वधोपायो दुरात्मनः। तेन गन्धर्वयक्षाणाम् देवतानाम् च रक्षसाम् अवध्योऽस्मीति वागुक्ता तथेत्युक्तम् च तन्मया। नाकीर्तयदवज्ञानात् तद्रक्षो मानुषांस्तदा तस्मात् समानुषाद्वध्यो मृत्युर्नान्योऽस्य विद्यते। एतच्छ्रुत्वा प्रियम् वाक्यम् ब्रह्मणा समुदाहृतम् देवा महर्षयः सर्वे प्रहृष्टास्ते भवंस्तदा। एतस्मिन्नन्तरे विष्णुरुपयातो महाद्युतिः शङ्खचक्रगदापाणिः पीतवासा जगत्पतिः। वैनतेयम् समारुह्य भास्करस्तो यदम् यथा तप्तहाटककेयूरो वन्द्यमानः सुरोत्तमैः। ब्रह्मणा च समागत्य तत्र तस्थौ समाहितः तमब्रुवन् सुराः सर्वे समभिष्टूय सन्नताः। त्वाम् नियोक्ष्यामहे विष्णो लोकानाम् हितकाम्यया। राज्ञो दशरथस्य त्वमयोध्याधिपतेर्विभो धर्मज्ञस्य वदान्यस्य महर्षि समतेजसः। अस्य भार्यासु तिसृषु श्रीकीर्त्युपमासु च विष्णो पुत्रत्वमागच्छ कृत्वात्मानम् चतुर्विधम्। तत्र त्वम् मानुषो भूत्वा प्रवृद्धम् लोककण्टकम् अवध्यम् दैवतैर्विष्णो समरे जहि रावणम्। स हि देवान् स गन्धर्वान् सिद्धांश्च ऋषिसत्तमान्। राक्षसो रावणो मूर्खो वीर्योद्रेकेण बाधते। ऋषयश्च ततस्तेन गन्धर्वाप्सरसस्तथा क्रीडन्तो नन्दनवने रौद्रेण विनिपातिताः। वधार्थम् वयमायातास्तस्य वै मुनिभिः सह सिद्धगन्धर्वयक्षाश्च ततस्त्वाम् शरणम् गताः। त्वम् गतिः परमादेव सर्वेषाम् नः परन्तप। वधाय देव शत्रूणाम् नृणाम् लोके मनः कुरु। एवम् स्तुतस्तु देवेशो विष्णुस्त्रिदश पुङ्गवः पितामह पुरोगांस्तान् सर्वलोकनमस्कृतः। अब्रवीत् 13 सर्वान् समेतान् धर्मसंहितान्। भयम् त्यजत भद्रम् वो हितार्थम् युधि रावणम्। सपुत्रपौत्रम् सामात्यम् समन्त्रिज्ञातिबान्धवम् हत्वा क्रूरम् दुराधर्षम् देवर्षीणाम् भयावहम्। 10 वर्षसहस्राणि 10 वर्षशतानि च वत्स्यामि मानुषे लोके पालयन् पृथिवीमिमाम्।
एवम् दत्त्वा वरम् देवो देवानाम् विष्णुरात्मवान् मानुष्ये चिन्तयामास जन्मभूमिमथात्मनः ततः पद्मपलाशाक्षः कृत्वात्मानम् चतुर्विधम् पितरम् रोचयामास तदा दशरथम् नृपम् ततो देवर्षि गन्धर्वाः सरुद्राः साप्सरो गणाः स्तुतिभिर्दिव्यरूपाभिस्तुष्टुवर्मधुसूदनम् तमुद्धतम् रावणमुग्रतेजसम् प्रवृद्धदर्पम् त्रिदशेश्वरद्विषम् विरावणम् साधु तपस्वि कण्टकम् तपस्विनामुद्धरतम् भयावहम् तमेव हत्वा सबलम् सबान्धवम् विरावणम् रावणमुग्रपौरुषम् स्वर्लोकमागच्छ गतज्वरश्चिरम् सुरेन्द्रगुप्तम् गतदोषकल्मषम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 15 सर्गः।